परमात्मने नमः। अथ पंचदशोऽध्यायः। अथ पंचदशोऽध्यायः। श्रीभगवानुवाच। श्रीभगवानुवाच। ऊर्ध्वमूलमधःशाखा। ऊर्ध्वमूलमधःशाखा। अश्वत्थं प्राहुरव्ययम्। अश्वत्थं प्राहुरव्ययम्। छन्दांसि यस्य पर्णानि। छन्दांसि यस्य पर्णानि। यस्तं वेद स वेदवित्। अधश्चोर्ध्वं प्रसुतास्तस्य शाखा। अधश्चोर्ध्वं प्रसुतास्तस्य शाखा। प्रबुद्धा विषयप्रवाला। प्रबुद्धा विषयप्रवाला। अधश्च मूलान्यनुसन्ततानि। अधश्च मूलान्यनुसन्ततानि। कर्मानुबन्धीनि मनुष्यलोके। कर्मानुबन्धीनि मनुष्यलोके। न रूपमस्येह तथोपलभ्यते। न रूपमस्येह तथोपलभ्यते। नान्तो न चादिर्न च सम्प्रतिष्ठा। नान्तो न चादिर्न च सम्प्रतिष्ठा। अश्वत्थमेनं सुविरूढमूलम्। अश्वत्थमेनं सुविरूढमूलम्। असङ्गशस्त्रेण दृढेन चित्वा। असङ्गशस्त्रेण दृढेन चित्वा। ततः पदं तत्परिमार्गितव्यम्। ततः पदं तत्परिमार्गितव्यम्। यस्मिन् गता न निवर्तन्ति भूयः। यस्मिन् गता न निवर्तन्ति भूयः। तमेव चाद्यं पुरुषं प्रपद्ये। तमेव चाद्यं पुरुषं प्रपद्ये। यतः प्रवृत्तिप्रसुता पुराणी। यतः प्रवृत्ति प्रसुता पुराणी। निर्माणमोहाजितसङ्गदोषा। निर्माणमोहाजितसङ्गदोषा। अध्यात्मनित्या विनिवृत्तकामाः। अध्यात्मनित्या विनिवृत्तकामाः। द्वन्द्वैर्विमुक्ता सुखदुःखसंज्ञैः। द्वन्द्वैर्विमुक्ता सुखदुःखसैन्ये। गच्छन्त्यमूढा पदमव्ययं तत्। गच्छन्त्यमूढा पदमव्ययं तत्। न तद्भासयते सूर्यो। न तद्भासयते सूर्यो। न शशाङ्को न पावकः। न शशाङ्को न पावकः। यद्गत्वा न निवर्तन्ते। यद्गत्वा न निवर्तन्ते। तद्धाम परमं मम। तद्धाम परमं मम। ममैवांशो जीवलोके। ममैवांशो जीवलोके। जीवभूतः सनातनः। जीवभूतः सनातनः। मनश्चेष्टानीन्द्रियाणि। मनश्चेष्टानीन्द्रियाणि। प्रकृतिस्थानि कर्षति। प्रकृतिस्थानि कर्षति। शरीरं यदवाप्नोति। शरीरं यदवाप्नोति। यच्चाप्युत्क्रामतीश्वरः। यच्चाप्युत्क्रामतीश्वरः। गृहीत्वैतानि संयाति। गृहीत्वैतानि संयाति। वायुर्गन्धानि वाशयात्। वायुर्गन्धानि वाशयात्। श्रोत्रं चक्षुस्पर्शनं च। श्रोत्रं चक्षुस्पर्शनं च। रसनं घ्राणमेव च। रसनं घ्राणमेव च। अधिष्ठाय मनश्चायम्। अधिष्ठाय मनश्चायम्। विषयानुपसेवते। विषयानुपसेवते। उत्क्रामन्तं स्थितं वापि। उत्क्रामन्तं स्थितं वापि। भुञ्जानं वा गुणान्वितं। भुञ्जानं वा गुणान्वितं। विमूढानानुपश्यन्ति। विमूढानानुपश्यन्ति। पश्यन्ति ज्ञानचक्षुषः। पश्यन्ति ज्ञानचक्षुषः। यतन्तो योगिनश्चैनं।
यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं पश्यन्त्यात्मन्यवस्थितं यतन्तो प्रकृतात्मानो यतन्तो प्रकृतात्मानो नैनं पश्यन्त्यचेतसः नैनं पश्यन्ति चेतसः यदादित्यगतं तेजो यदादित्यगतं तेजो जगद्भासयते जगद्भासयते किलं यच्चन्द्रमसि यच्चाग्नौ यच्चन्द्रमसि यच्चाग्नो तेजो विद्धि मामकम् तत्तेजो विद्धि मामकम् गामाविश्य च भूतानि गामाविश्य च भूतानि धारयाम्यहमोजसा धारयाम्यहमोजसा पुष्णामि च सदिः सर्वाः पुष्णामि च सदिः सर्वाः सोमो भूत्वा रसात्मकः सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टो मत्स्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृतेर्विदेव चाहम् द्वाविमो पुरुषो लोके चरक्षाक्षर एव च चरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते कूटस्थोऽक्षर उच्यते उत्तमपुरुषस्त्वन्यः उत्तमपुरुषस्त्वन्यः परमात्मेत्युदाहृतः परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य यो लोकत्रयमाविश्य भर्तव्यय ईश्वरः बिभर्त्येश्वरः यस्माक्षरमतीतोः यस्माक्षरमतीतोः अक्षरादपि चोत्तमः अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च अस्मिन् प्रथितः पुरुषोत्तमः यो मामेवमसम्मूढो यो मामेवमसम्मूढो जानाति पुरुषोत्तमम् जानाति पुरुषोत्तमम् स सर्वविद् भजति मां स सर्वविद्भजति मां सर्वभावेन भारत सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ मिदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत कृतकृत्यस्य भारत कृतकृत्यश्च भारत कृतकृत्यस्य भारत ॐ तत्सदिति ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु श्रीमद्भगवद्गीतासूपनिषत्सु योगशास्त्रे योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः नाम पञ्चदशोऽध्यायः